श्रीकृष्णपरब्रह्मणे नमः ॐ भरदरं विष्णुं ससिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः ॐ कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिं ॐ व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वैब्रह्मनिदये वासिष्ठाय नमो नमः ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं यासं ततो जयमुदीरयेत् ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता द्वादशोऽध्यायः भक् योगः अर्जुनं वाच एवं सततयुक्ताय भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्यमनोये माम् नित्ययुक्तावुपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः येत्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोदिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायं तवुपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्था मय्या वेसितचेतसां मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्ये वा ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनं जया अभ्यासेप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वं सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं सर्वकर्मफल गं ततः कुरु यतात्मवान् सेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागास्सान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुणैव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टस्तततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो यो मद्भक्तः समीप्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगये मुक्तो यः स च उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः समीप्रियः यो न हृष्यति न त्वेष्टि न शोचति न काङ्क्षति शुभाशुभरित्यागी भक्तिमान्यः समीप्रियः समः च मित्रे च तथामानावमानयोः शीतोष्णसुखदुःख ु समस्सङ्गविवर्जितः तुल्यनिन्दास्तु तिर्मौनि सन्तुष्टो येन केनचेत् अनिकेतस्तिरमते भक्तिमान्मे प्रियो नरः ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते श्रद्धदानामत्परमाः भक्तास्तेऽतीव मे प्रियाः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु